शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा